హలో అండి అందరూ బాగుండారా మయితే బాగున్నాము కృష్ణాష్టమి ఎలా జరుపుకున్నారా అందరూ బాగా జరుపుకున్నారా అందరూ ఎలా జరుపుకున్నారో కామెంట్లో పెట్టండి ఈరోజు కృష్ణాష్టమి సందర్భంగా ఒక అధ్యాయము పారాయణం చేశాను వినండి ఎలా ఉంది కామెంట్లో పెట్టండి అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి సబ్స్క్రైబ్ చేసుకోకుండా అంటే చేసుకొని మీ ఫ్యామిలీ ఫ్రెండ్స్కి షేర్ చేయండి వీడియో పూర్తిగా చూసాక లైక్ చేయండి తప్పకుండా చేస్తారు కదండి థ్యాంక్ యూ ఫర్ వాచింగ్ ధన్యవాదాలండి అందరికీ శ్రీ పరమాత్మనే నమద్భగవద్గీత అథో అర్జున ఉం సతయుక్త స్వామి ते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच ये मा नित्ययुक्ता उपासते श्रद्धया त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलन्ध्रुवम् सन्नियं येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता, अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि ते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात्पार्ता मय्यावेशितचेतसा मय्येव मनाधत्स्व मयि शिष्यसि मय्येव अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्मपरमो मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुम् अद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान् श्रेयो इस्यते द्यानात कर्म फलत्यागस त्यागाच्चांति रनंतरं अध्वेस्टा सर्वभूताना मैत्रह करुन एवचा निर्ममो निरहंकारस समदुखस सन्तुष्टः सतत अयोगी यतोत्तम दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मत्भक्तस्मे प्रियः यस्मानो द्विजते लोको लोकोन्नो द्विजते जयः हशामर्षभयोद्वेगै आश्रा मुक्तो यस्नचमे प्रसुचिद्धक्षा उदासीनुगतव्यतः सर्वारंब परित्यागी यो मद्भक्त समेप्रियाः यो न हृष्यति न द्वेस्टि न शोचति न कांश्वति शुभा शुभा परित्यागी भक्त शक्तिमान्यः स मे प्रियः समः च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समःसङ्गविवर्जितः तुल्यन्निन्दास्तु तिर्मौ सन्तुष्टो येन केनचित् मे प्रियो नरः ये तु धर्म्यामृतमिदै यथोक्तं पर्युपासते श्रद्धधानामत्परमा भक्तास्तेतीव मे प्रियाः ओ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु कृष्णार्पणमस्तु